ಇನ್ನೆಲ್ಲ ಆಯ್ತಪ್ಪ ಅಡಿಗೆ. ಆಯ್ತು. ಶಾಂತಿಕರ್ತಾರಃ ಪುಷ್ಟಿಕರ್ತಾರಃ ಶ್ರೀಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ಧ್ಯಾನ ಸಾವಧಾನಾಃ ಯಂ ಬ್ರಹ್ಮ ವೇದಾಂತ ವಿಧೋ ವದಂತೆ ಪರಂ ದಧಾನ್ಯಂ ಪುರುಷಂ ದಧಾನ್ಯೇಹ ವಿಷ್ಣಾರ್ಗತೆ ಕಾರಣಮೇಶ್ವರಂ ಹ್ಯಾಸ್ಮೈ ನಮೋ ವಿಘ್ನ ವಿನಾಯಕಾಯ. ಸಾವಧಾನಾಃ वेधानाञ्च घटो घटो घट घटो घाटो घटो घण्टिकाः बाकुल्यालभको भको भक भको भाको भको पक्षिकाः विध्वन्द्वञ्च शिखि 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 शिक्षकेः राधान् स्वान जया जया जय जया श्रीराजराजेश्वरीः अम्बायै नमः। सुलग्नाः सावधानाः शुभमुहूर्ते सावधानाः श्रीलक्ष्मीनारायण ध्याना सावधानाः कल्याणं गमः कृत्वा या प्रणीर्या बला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रदोस्तास्तानामुञ्चन्त्वगम्मतः सर्वं वै पूर्णाहुतिः अस्तमेवाप्नोति अतो वै पूर्णाहुतिः तस्यामेव प्रविष्टति स्वाहा। पूर्णाहुतिः। मे धारा ज्योति मे धारा धारा मे ज्योतिः ओं वैराजे महोर्महोर्यज्ञने बृहस्पतिर्दामकानि सुखं मधुमतीं देवेभ्यो वासुपुत्रेकं शुश्रूषेण्या मनुष्येभ्यं सम्पा देवावन्तु शोभाये पितरोऽनुभवन्तु। ॐ शान्ति शान्ति शान्तिः। वसोद्धाराः आदित्येन मध्यस्थाः हनुमतेन मध्यस्थाः ನೋಡಿ ನಮ್ಮ ಕಡೆ ಹನುಮತೇನ ಮಧ್ಯಸ್ಥಾः सरस्वतेन हे देवसविता प्रसविः यज्ञेश्वरायामि। यज्ञेश्वराय नमः। आज्योपहारं आज्योपहार नैवेद्यं मधु। ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे देवेभ्य स्वाहा। ಇಟ್ಟಿದ್ದಲ್ಲ ಅಲ್ಲಲ್ಲ ದರ್ಬೆ ಅಲ್ವಾ?